गणेशपुराणं क्रीडाखण्ड सप्तसप्ततितमोऽध्यायः। सिन्दूरान्वितकृत्याणि कावच इति तद्वचनं श्रुत्वा क्रोधात् वह्निकणान्वमन् यथा सिंहो गजानीकं याति तद्वद्ययोऽसुरान्। सिन्दूर्मुष्टि प्रहारेण जघान बलसूदनं पपात स धरापृष्ठे वाताहत इव द्रुमः। बालदेशे कुबेरं च हनौ च वरुणं यमम् पृष्ठदेशे जघानासौ चक्राघातेन दैत्यराट्। तालुदेशे पावकं च मन्मथं लत्तयाहनत् अनिलं पादघातेन शनैश्चरमपोथयत्। सोमं भौमं भ्रामयित्वा तत्याज भूतले बलात् पृष्ठभागे हनच्चैव सनकं च सनन्दनम्। नासत्यो नारदश्चापि कुत्रापि च पलायिताः ततः पलायिता सर्वे दृष्ट्वा वीर्यं सुरास्तदा। पतिता मूर्छितः केचित् दैत्यश्चक्रेण माधवम् मुष्टिदेशे जघानासौ चक्रं तस्यापतद्भुवि। माधवो गदया मूर्ध्नि दैत्येशं तमताडयत् वञ्चयित्वा च शतधा गदां स्वां च व्यचिक्षिपत्। ज्ञात्वा पराक्रमं तस्य प्रोचेतं मधुसूदनः वरयस्व वरं दैत्य यत्ते मनसि वर्तते। नैतादृशो मया दर्शी पुरुषार्थोऽसुरे क्वचित् ततो ब्रवीद् दैत्यपतिः परमाह्लादसंयुतः। यदि तुष्टोऽसि देवेश यदि देयो वरो मम गण्डकी नगरे मे त्वं परिवारयुतो हरे। सार्वकालं वस विभो नान्यं याचे वरं परम्। तत ऊचे महाविष्णुः स्थास्यामि नगरे तव दत्तो वरो यतो नूनं ततोऽस्मि वशगस्तव। ततः स सत्यलोके च कैलासे वैष्णवेपदे आस्थापय दैत्यपतीन् स्वयं शाक्रे पदे वसत्। तत्राप्यन्यं स्थापयित्वा रमापतियुत स्वयं। वाद्यं दुन्दुभिर्निर्घोषैः स्वपुरीं गण्डकीं यया नुवन्ति बन्दिनस्तं तु निदृशो भूत्मुमान् क्वचित्। नुवन्ति बन्दिनस्तं तु निदृशो भूत्पुमान् क्वचित्। येन विष्णोर्गृहं स्वीयं जित्वा नाये सुरान् बहून् ददृशुर्नागरास्तस्य समीपे वरुणं हरिं कुबेरं देवमुख्यांश्च ततः स्वभवनं ययुः। ततः प्रोचे हरिं दैत्यो गण्डके नगरे सुखम्। विहरस्वामरै सार्धं ततः सोऽपि तथा करोत्
परीतो दूरतो दैत्यो दैत्यानन्यान्यवेशयत् ततो देवा हरिं प्रोचुः किं कृतं गरुडध्वज त्यक्त्वा स्वविक्रमं किं त्वं स्थितोऽत्यानन्दनिर्भरः कथं कारागृहे प्राप्ता मृत्युलोकं गता कथमन्तो भवेदस्य भोगस्य जगदीश्वर तत ऊचे हरिः सर्वान् कालो ये दुरतिक्रमः कालेन जायते सर्वं ह्रसते वर्धतेऽपि वा तस्मात् कालं प्रतीक्षध्वं कालयेनं ग्रसिष्यति एवं जित्वा त्रिलोकीं स महाबलपराक्रमः ततो दैत्यो जगौ सर्वं वृत्तान्तं पितरौ मुदा आशिषं ददतुस्तौ च ज्ञात्वा पौरुषमस्यः ततो दैत्यो दुष्टमतिर्भूतले समघोषयत् देवद्विजगवामर्चा क्रियते येन केनचित् स हन्तव्योऽथवा साधुराणेयो मम सन्निधा प्रतिमा यत्र यत्र स्यात् तां भङ्क्त्वा निक्षिपेचले ममैव प्रतिमां कृत्वा पूजयन्तो गृहे गृहे प्रबोधयन् सिन्धुवचो दूता एवं स्थले स्थले भङ्क्त्वा प्रासादमूर्तिश्च तो ये गाधे च चिक्षिपुः सिन्धोश्च प्रतिमां कृत्वा स्थापयन् परमादरात् पूजार्थं राक्षसाश्चापि ततो याता निजं पतिम् ऊचुर्वैनाकहर हरे भाणो रामादिकाः प्रतिमा प्रवेभज्याशु क्षिप्ता सर्वमहाजले तवैव प्रतिमास्तत्र स्थापिता राक्षसापि पूजार्थं स्थापिता स्वामिन्नागताश्च तावान्तिकम् एवं धर्मस्य सर्वस्य विच्छित्ति समजायत यज्ञदान स्वधा स्वाहा वषट्कारान्न चाकरोत् देवद्विजगुरूणां च पूजनं क्वच नाभवत् मेरुं याता ऋषिगणाः केचिद्भ्रंशमुपगताः एवं त्रैलोक्यप्रबला दैत्या जाताश्च राक्षसाः विलीना निधनं प्राप्ताः साधवो देवतागणाः यत देवगणामोक्षं सिन्धो प्राप्ता शृणुष्व तत् यत देवगणामोक्षं सिन्धो प्राप्ता शृणुष्व तत् इति श्रीगणेशपुराणे क्रीडाखण्डे सप्तसप्ततितमोऽध्यायः।